ं सत्समिन्दते विष्णो यत्परमं पदं पर्याहान्तरायाय सर्वे गौर्मादिरात्र उत्तममहन् भवति सर्वस्यात्यै सर्वस्य जि सर्वमे तेना सर्वं जयतिशान्तिः ॐ विष्णोर्गं वीर्याणि प्रवचनं यः पार्थिवानि मिवमे रजांसि यो भ यदुत्तरगं विष्णोः लोमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमलोकस्य नरो यदेव ेव प्रथिने चेतां विचक्रमे च कथमहित्वा तविष्णुरस्तु तव सस्तविरस्य नाम अतो देवा अवन्तरो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदा विष्णुर्विचक्रमे त्रेदानन्द्रपदं समोणमस्य पातुं सुरे पदा विचक्रन् पुरुषं पशुं तं यज्ञं वरीषि प्रोक्षण्ण पुरुषं जातमग्रतः तेन देवा देवायजन्त तस्माद्यज्ञात् सर्वहुतः संवृतम् वृषदाज्यम् पशुपुस्तादृत्तक्रेराहमेतम् पुरुषम् आदित्यवर्णम् तमसत्तु पारे सर्वाणि रूपाणि विचित्य धीरः कृत्वा अभिवदन्

నిత్య శరీరస్ నిత్యమసు ప్రియకాంకాయ కళ్యాణ శ్రీవేంకట నివాస శ్రీనివాసాయ మంగళం దిత్యానంద కూర వీరాజనం దర్శయాము

विनयस्तरणते श्री जिनदश शरणं मम बोम राजता तपीय सुभावा कलित्म संमदा विषादायुगस्थिति पुरुसेवांत सिद्धास्या श्री जिनदश शरणं मम बोम राजता तपीय सुभावा दुर्वास सचाप मात्र्य यंबलीशार्दमञ्जयह नाना वतरधारी श्री

Satya Nirajana, Nikasatya Nirajana, Kalati Nemanunaku Yunina Vikrampertu Nirajana, Nitya Nirajana, Anunitani, Vikunavi Tunaku Divik Pilukunaku Kailukya Kunana, Abaduta Nirajana, Abaduta Nirajana. दूताय भूताय दूता नेता खलु योगी राजा विराजाय दत्तात्रेयाय मंगलम् अत्रि मौनी च पुण्यत्रे कोशाद महाराज सूर्यचंद्रादि रूपाय दत्तात्रेयाय मंगलम् सर्व सिद्धि पदो वेदा ब्रह्म मूल सुजायत सिद्ध राजा विराजाय दत्तात्रेयाय मंगलम् अज्ञानंदम अज्ञानं ज्ञानदीपबोधरूपाय दत्तात्रेयाय मंगलम् त्वमाय गुणगुप्ताया मायामुक्ताय मुक्तये भरतु रामनादाय दत्तात्रेयाय मङ्गनम् आदिनादाय नादाय गुरूणां चक्रवर्तिने घोनरूपाय देव्याय दत्तात्रेयाय मङ्गनम् देव देवा देवदेय धीराय जिूपाने दुग्धनाथा श्यामात्रेय मंगलम यदु प्रहलाद साधार्पदेशमूर्ति दिगंबराय पूजा दत्तात्रेयाय मंगलम संवत्ती